अथ षष्ठं स्कन्धः। अथ श्रीमन्नारायणीयं द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमे। गुरोर्गिराकाननमेत्य दृष्टवान् सुदृष्टशीलाङ्कुलटां मदाकुलाम्। स्वतः प्रशान्तोऽपि तदा हृदाशयः स्वधर्ममृत्सृज्य तया समारमन्। अधर्मकारी दशमी भवन् पुनः तथौ भवन्नाम युते सुते रतिम्। समृत्युकाले यमराज किङ्करान् भयङ्करां श्रीनभिलक्षयन् भिया पुरा मनाक्त्वत् स्मृति वासनाबलात् जुहावनारायणनामकं सुतम्। दुराशयस्यापि तदा त्वद्निर्गतस्त्वदीयनामाक्षरमात्रवैभवात् पुरोभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोरमाः। अमुञ्च सम्भाष्य विकर्षतो भटान् विमुञ्चतेत्यारुरुधुर्बलादमे। निवारितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलन्यवेदयन्। भवन्तु पापानि कथन्तु निष्कृते कृतोऽपि भो दण्डनमस्ति पण्डिताः। न निष्कृतिः विदिता भभादृशाम् इति प्रभो त्वत्पुरुषा भभाशिरे। श्रुतिस्मृतिभ्यां व्रतादयः पुनन्ति पापन्नलुनन्ति वासनाम्। अनन्तसेवा तु निष्कृन्तति द्वयीम् इति प्रभो त्वत्पुरुषा भभाशिरे। अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता। यदग्रहीन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा भभाशिरे। नृणाम बुद्ध्यापि मुकुन्दकीर्तनं दहत्यघौघान् महिमास्य तादृशः। यथाग्निरेधांसि यथौषघं गदान् इति प्रभो त्वत्पुरुषा भभाशिरे। इतीरितैर्याम्य भटैरपाश्रिते भवद्भटानां च गणे तिरोहिते। भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ। स्वकिङ्करावेदनशङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति। स्वकीयभृत्या न शिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणा किल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं त्रयोविंशतिदशकं दक्षचरितं चित्रकेतुपाख्यानं च। प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनौ व्यधितसर्गविवृद्धिकामः। आविर्बभूविथ तदा लसदष्टबाहुः तस्मै वरं ददिथताञ्च वधूमसिग्नीं। तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः। नैकत्र वासमृषये समुमोच शापं भक्तोस्तमद्वृषिरनुग्रहमेव मेने।
षष्ट्या तथो द्रुहितृभिः सृजतः कुलौघान् दौहित्र सूनुरथ तस्य स विश्वरूपः त्वत्सोऽस्तवर्मितमजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वचैत्रः प्राक्षुरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमत तत्र हते सतप्नी सङ्गैरमुह्य दवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसादयाळुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चनविधौ नृपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिमन्द्रव भजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः तत्त्वात्मतत्त्वमनुगृह्य तिरोदधात त्वद्भक्तमौलिरतसोऽपि स लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गादिरेकरहितो ललितं चचार अत्यन्तसङ्कविलयाय भवत्प्रणुन्नः नूनन् सरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारीं तं शङ्करं परिहसन्नुमयाभिषेपे निःसम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्तासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरपि भ्रममपास्यत् गतवदन्ते त्वत्सेवनेन दितिरिन्द्रवधोत्यतापि तान् प्रत्युकेन्तेन्द्र सुहृतो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमव मां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतुपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते।